गणाः राक्षस्यो विघ्नकारिण्यो याश्चान्या विघ्नकारिकाः क्षुत्पिपासा तथा निद्रा तथान्ये ये च विघ्नदाः दूरादपि पलायन्ते कवचस्य प्रसादतः निर्भयो जायते मत्यः तेजस्वी भैरवो यमः समासक्तमनश्चापि जपहोमादिकर्मसु भवेच्च मन्त्रतन्त्राणां निर्विघ्नेन सुसिद्धये। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौबेर्यां पातु मे देवी श्रीविद्यापगलामुखी ऐशान्यां पातु मे